जीवाजनवः ओम् माध्यमिगमतवनकुठारा जनवः ओम् पतिपदम् प्रत्यक्ताजाधिराजाजनवः ओम् श्रीगुरुसार्वभौमा जनवः ओम् श्रीभूमद्राघवेन्द्रयतीन्द्राजनम् श्रीराघवेन्द्र तव चरणम् भजाबिषागत भवतरणम् श्रीसुधीन्द्रकरकञ्जसम्भवम् सुधांशुमुखसंस्तुतभाविभवम् करुणाभरणम् इति श्रीव्यासतत्त्वज्ञतीर्थकृत श्रीराघवेन्द्रस्तुतिः श्रीराघवेन्द्रकवचम् ओ कवचम् राघवेन्द्रस्य जतेन्द्रस्येत्यखद्योतख्योतप्रतापम् रामवानसम् धृतकाशायवसनम् तुळसीहारपक्षसम् दोर्दण्डविलधद्दण्डकमण्डलुमिकादितम् त्वप्रदर्शकः इष्टप्रदाने कल्पतृश्रोत्रे श्रुत्यर्थबोधकः भव्यस्वरूपो मेनासाम् जिह्वाकूलसङ्घाग्निचर्यकः निरस्तदोषमेषः कण्ठम् वाचकृत् कद रक्षमतवर्धन विजयेन्द्रकोत्थसु श्रीराघवेंद्रो नखानवधु सर्वान्सर्वशास्त्र विशारद अपरोक्षी श्रीश प्राच्यादावत सदि तिकुक्षिणान् प्रोगान् गुरुवर्यप्रसादतः त्वदक्षिण नमस्कारान् गुरोर्वृन्दावनस्य यः करोति परया भक्त्या तते तत्कवचम् पठन् त्वदत्यस्तत्विडपुङ्गबालयलसन्मन्त्रालयाख्ये पुरे नव्येशत ನಮಸ್ಕಾರ ಎಲ್ರಿಗೂ ಇವತ್ತು ರಾಘವೇಂದ್ರ ಸ್ವಾಮಿಯವರ ಮೂರನೇ ದಿನದ ಆರಾಧನಾ ಮಹೋತ್ಸವ ನಡೀತಾ ಇದೆ ಮಂತ್ರಾಲಯದಲ್ಲಿ ಇವತ್ತು ನಮ್ಮನೆ ರಾಘವೇಂದ್ರ ಸ್ವಾಮಿಯವರ ಪೂಜೆ ಅಭಿಷೇಕ ಎಲ್ಲ ಮುಗ್ದಿದೆ ಯಾರ್ಯಾರು ರಾಘವೇಂದ್ರ ಸ್ವಾಮಿಯವರ ಆರಾಧನೆ ಇದ್ದೀರಾ ಅವ್ರಿಗೆಲ್ಲ ಒಳ್ಳೇದಾಗಲಿ ರಾಘವೇಂದ್ರ ಸ್ವಾಮಿ ಆಯಸ್ಸು ಆರೋಗ್ಯ ಐಶ್ವರ್ಯ ಕೊಟ್ಟು ಕಾಪಾಡಲಿ ಅಂತ ರಾಯರ ಹತ್ರ ಕೇಳ್ಕೋತೀನಿ ಥ್ಯಾಂಕ್ ಯು